नमस्ते, मम नाम अनीशा। अहमद्य पञ्चतन्त्रस्य काकोलूकीयतन्त्रे विद्यमानां ब्राह्मणचौरब्रह्मराक्षसकथा कथयामि। कथायाः परिचयश्लोकः एवमस्ति। शत्रवोऽपि हितायैव विवदन्तः परस्परम्। चौरेण जीवितं दत्तं, राक्षसेन तु गोयुगम्। अस्ति कस्मिंश्चित् अधिष्ठाने दरिद्रो द्रोण नाम ब्राह्मणः। तस्य च केनापि यजमानेन अनुकम्पया शिशुगोयुगं दत्तम्। ब्राह्मणेन च बालभावत् आरभ्य याचित् घृततैलयवसादिभिः संवर्ध्य सुपुष्टं कृतम्। तच्च दृष्ट्वा कश्चित् चौरः चिन्तितवान्, अहमस्य ब्राह्मणस्य गोयुगमिदम् अपहरिष्यामि। एवं निश्चित्य निशायां बन्धनपाशं गृहीत्वा यावत् प्रस्थितः तावत् अर्धमार्गे प्रविरलतीक्ष्णदन्तपङ्क्तिः, रक्तनयनः, शुष्ककपोलः, पिङ्गलश्मश्रुकेशशिरः कश्चित् दृष्टः। तदा तीव्रभयात् चौरः अब्रवीत्, को भवान्? स आह, सत्यवचनोऽहं ब्रह्मराक्षसः, भवानपि आत्मानं निवेदयतु। सोऽब्रवीत्, अहं क्रूरकर्मा चौरो दरिद्रब्राह्मणस्य गोयुगं हर्तुं प्रस्थितोऽस्मि। राक्षसोऽब्रवीत्, भद्र, षष्ठान्नकालिकोऽहम्, अतः तमेव ब्राह्मणमध्य भक्षयिष्यामि। अथ तौ तत्र गत्वा एकान्ते कालम् अन्वेषयन्तौ स्थितौ। प्रसुप्ते च ब्राह्मणे तद्भक्षणार्थं प्रस्थितं राक्षसं दृष्ट्वा चौरोऽब्रवीत्, भद्र, नैष न्यायः, यथो गोयुगे मयापहृते पश्चात्त्वमेनं ब्राह्मणं भक्षय। सोऽब्रवीत्, कदाचिदयं ब्राह्मणो गोशब्देन जागरितः भवति, तदानर्थकोऽयं ममारम्भः स्यात्। चौरोऽब्रवीत्, यदि तव भक्षणसमये अन्यः विघ्नः भवति, तदहमपि न शक्नोमि गोयुगमपहर्तुम्। इत्थं विवादतोः तयोः शब्दात् ब्राह्मणः जागरितः अभवत्। तं चौरोऽब्रवीत्, ब्राह्मण, त्वाम् अयं राक्षसः भक्षयितुम् इच्छति। राक्षसोऽप्याह, ब्राह्मण, चौरोऽयं गोयुगमिदम् अपहर्तुम् इच्छति। तदा ब्राह्मणः इष्टदेवतामन्त्रध्यानेन आत्मानं राक्षसात् लघुडप्रहारेण च गोयुगं चौरात् रक्षितवान्। धन्यवादः।